कुञ्जिकास्तोत्रमुत्तमम् येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत् नाकवचम् नार्गलास्तोत्रम् कीलकम् न रहस्यकम् नासूक्तम् नापि ध्यानम् च नान्यासो न च वाचनम् कुञ्जिकापाठमात्रेण दुर्गापाठफलम् लभेत् अधिगुह्यतरम् देवि देवानामपि दुर्लभम् गोपनीयम् प्रयत्नेन स्वयोनेव पार्वती मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम् पाठमात्रेण संसिध्ये कुञ्जिकास्तोत्रमुत्तमम् ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हूं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डा